वेचन्ताय च नमः कूप्याय च वड्याय च नमो वीर्याय च तव्याय च नमो मेघ्याय च विद्युताय च नमो वर्ग्याय च नमो वात्याय च रेग्म्याय च नमो वास्तव्याय च वासुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शंगवे च पशुपतये च नमो उग्राय च भीमाय च नमो ग्रेवदाय च दूरेवदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शंभवाय च मयोभवाय च नमः शंकराय च मस्कराय च नमः शिवाय च शिवतराय च नमः पाजाय च वाजाय च नमः प्रतरणाय चोत्तरणाय च नमः तीर्थ्याय च कूल्याय च नमः शक्त्याय च भेन्याय च नमः सिकत्याय च प्रभाजाय च नमः कीकुंशिलाय च क्षेणाय च नमः कपदिने च पुलस्ताय च नमः हिरण्याय च प्रपदयाय च नमो व्रज्याय च गोष्ठ्याय च नमः तल्प्याय च गेजाय च नमो ऋतजाय च निवेक्याय च नमः काट्याय च कपदिष्टाय च नमः शुष्क्याय च हरित्याय च नमः पाकुंसव्याय च रजस्याय च नमो लोप्याय च लव्याय च नमो ऊर्व्याय च सूर्याय च नमः पर्णाय च पर्णसदाय च नमः उद्ग्रमाणाय च विघ्नते च नमः आकिदते च प्रकिदते च नमः कुकृद्भ्यो धनुकृद्भ्यश्च वो नमो नमो वः किरिकेभ्यो देवानागुंकैदेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नमः आनिरेहतेभ्यः द्रापे अंधसुस्पदे दरिजनीललोहितासां प्रजानामेकां पशूनां मा ब्रह्मारो मोचनः किञ्चन ममता इमा रुद्राय तपसे कपदिनी चैद्विराय प्रवरामहे मतिः सदा शमसद्विपदे चतुपदे विश्वम्भुसङ्ग्रामे अस्मिन् ननातुरं न जाते रुद्र शिवा तनोः शिवा विश्वाहा बेकची शिवा रुद्रस्य बेकची तया नो मृडजीवसे परिणो सेतुर्पणि मृणक्तु परित्वे कस्य दुर्मतिरगायो अवसिरामे कवद्विस्तनुकमीडसुकायतनयाय मृड मीढुष्टमशिवतमशिवो न हसुमना भव परमे वृक्षायुधनिधाय कृतिं वसान आचर पिनाकं दिव्रदागहि विकृतविलोहित नमस्ते अशुभगवः चासे सहसगुङ्गे तयोन्यमस्वन्निपपन्तुताः सहस्राणि सहस्रशो बभुस्तव एतयः तासामीशानो भगवः पराचीनामुखाकृति असङ्ख्याता सहस्राणि च रुद्रादिभूम्यां महते काकुं सहस्रयोजने वदन्वानि